भगवते रुद्राया ओम् नमस्ते रुद्रमण्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात त इषुः शिवतमा शिवम् बभूव ते धनुः शिवा शरव्यायातवत या नो रुद्रमृडया याते ते रुद्र शिवा तनूरघोरापापकाशिनी तया नस्तनु वा शन्तमया गिरिशन्ताभि चाकशीः बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि पुरुषम् जगत् शिवे नव च सात्वा गिरिशाच्छा वदामसि यथा नः सर्वमि जगदयक्ष्मगुम्सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहेकश्च सर्वा आञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सु ये छे मागुम् रुद्रा अभितो दिक्षश्रिता सहस्रशो महे असव्यो वसर्पति नीलग्रेवो विलोहितः उतैनम् गोपा अदृशन्न ैनम् विश्वा भूतानि स दृष्टो मृणयाति नः नमो अस्तु नीलग्रेवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वा नोऽहं तेभ्यो नमः విశ్వభువనా సర్వాన సు జన్మ నక్షత్ర వశాత్తు నామ నక్షత్ర వశాత్తు ఏ దోషములున్నా ఈ నక్షత్ర హారతిని దర్శించడం వల్ల आया दोष परहारू जरिया जगदीश हर स्वामी सके साई भक्त जना संरक्षक भक्त जना रक्षक